श्री गुरुभ्यो नमः, श्री वेद पुरुषाय नमः, हरिः ओम। देव देवोत्तम देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक ऋषिगण वंद्य सच्चिदानंदात्मन यजुर्वेद प्रिय यजुर्वेद देवाम अवतारय हरिः ओम। हरिः ओम। सहस्रशिरेखापुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुख एवेदगुं सर्वं यद्भूतं यच्य भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदैत् पुरुषः पादोष्येहावत्पुनः ततो विक्वं व्यक्रामत्साशना नशने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद् यज्ञात् सर्वहूतः संभृतं पृखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्याग्राम्याश्च जे तस्माद् यज्ञात् सर्वहूत ऋचः शामानि जग्निरे छन्दागुंसि जग्निरे तस्माद् यजुस्तस्माद् जायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्निरे तस्मात् तस्मात् जाता अजावयः तं यज्ञं बर्हि क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखयश्च जे यत्पुरुखं व्यदधुः कतिधाव्य कल्पयन् मुखं किमस्यासीत् किं बाहू किमुरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहू राजान्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुंसूद्रो अजायत चंद्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणाश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिखणोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकाः अकल्पयन् यत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं गृह्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यद्यज्ञन्तन्वाना अवद्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिवैरसा च विश्वकर्मणाः समवर्तताग्रे
तस्य त्वष्टा विदधद्रुपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमा दित्यवर्णान्तमसः परस्तात् तमेव विदित्याति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरजायमाणो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवना निविश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये जस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या वहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातम् इखणान्निखाणामुम् इखाणा सर्वलोकम् इखाणा हरिः ओम् ओम शांति शांति शांति।